Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yoga, Shlokas 35 and 36. Bhayadranadu paratam mansyante tvam maharathaha yeshanchatvam bahumataha bhutva yasyasi laghavam अवाच्य वादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् भयाद्रणादु परतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हरिः ओम्।